सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। बर्हानपुरे केशवशास्त्री नाम कश्चन जनः आसीत्। सः नितरां दरिद्रः। एकदा सः स्वस्य दारिद्र्येण दुःखितः सन् भगवतः शिवस्य आलयं गत्वा तस्य सन्निधौ अश्रूणि मुञ्चन्, भगवन्, भवान् किमर्थं शिलारूपः अस्ति? भवान् मम प्रार्थनां न शृणोति किम्? अहं भवन्तम् ऐश्वर्यं न याचितवान्। मरणावस्थायां स्थितस्य मम पुत्रस्य औषधार्थं किञ्चित् धनं प्रार्थितवान्। वैद्यः मम पुत्रस्य चिकित्सार्थं 100 नाणकानि अपेक्षते। कुतः आनीय ददानि तावत् धनं? मम प्राणान् स्वीकृत्य वा पुत्रं रक्षतु भगवन् इति सखेदं प्रार्थितवान्। क्षणकालं यावत् सर्वत्र मौनम् आसीत्। तदा एव देवालयात् बहिः कश्चन कोलाहलः श्रुतः। तत्र कश्चन अपरं वदति स्म, महाराज, एतां रात्रिम् अत्रैव यापयामः, यतः भवान् ज्वरपीडितः अस्ति। अत्र रात्रिं यावत् यदि विश्रान्तिः स्वीक्रियते तर्हि प्रातः प्रयाणं सुकरं भवेत् इति। केशवशास्त्री तेषां सम्भाषणं श्रुत्वा ज्ञातवान् यत् आगरादुर्गात् पलायितः शिवाजीमहाराजः तस्य 4 अनुचराः च सन्ति एते इति। तदा एव तेन आगरादुर्गात् शिवाजीमहाराजः पलायितः अस्ति, तस्य बन्धनाय अपेक्षितां सूचनां यः ददाति तस्मै पारितोषिकं दीयते इति पूर्वदिने एव नगरे कृतम् उद्घोषणं स्मृतं। झटिति सः एनं विषयं स्थानीयं यवनाधिकारिणं सूचयामि, तदा सः मह्यं विपुलं धनं ददाति, तेन मम पुत्रं रक्षामि इति चिन्तितवान्। एवं विचिन्त्य सः झटिति ततः निर्गत्य गृहं गत्वा पत्नीपुत्रादिभिः सह अस्मिन् विषये चर्चां कृतवान्। ततः स्वयं वार्तां निवेदयितुं यवनाधिकारिणः समीपं गतवान्। परन्तु तस्य पुत्रस्य शय्यासमीपे उपविष्टा केशवशास्त्रिणः स्नुषा एतं विषयं ज्ञातवती। सा चिन्तितवती यत् आसन्नमरणं पतिं रक्षामि उत सहस्राधिकहिन्दुजनानां रक्षकं शिवाजीमहाराजम् इति। तदा तु सर्वत्र यवनानां प्राबल्यम् अधिकम् आसीत्। शिवाजिः हिन्दुसमाजस्य रक्षणाय अहर्निशं चिन्तयति स्म। यदि सः एव गृहीतः भवति तर्हि यवनाः तं दारुणतया मारयन्ति। पुनः हिन्दूनां रक्षणं को वा कुर्यात्? अतः कथमपि शिवाजी रक्षणीयः इति सा निश्चितवती। तस्यां रात्रौ एव एकाकिनी धावन्ती सा तं देवालयं प्राप्तवती। तत्र शिवाजीमहाराजं दृष्ट्वा निवेदितवती च, मम श्वशुरः स्वपुत्रस्य मम पत्युः प्राणरक्षार्थं धनार्थं यवनाधिकारिणः समीपं गतः, अतः भवन्तः झटिति इतः गच्छन्तु इति। ततः सा स्वगृहं गतवती। यदा केशवशास्त्री सेवकैः सह देवालयं प्राप्तवान् तदा शिवाजी तत्र नासीत्। अतः खिन्नाः सेवकाः ततः निर्गताः। केशवशास्त्री धनं न प्राप्तम् इति खेदेन एव देवं वन्दितुं देवालयस्य अन्तः प्रविष्टवान्। तत्र 100 सुवर्णनाणकैः पूर्णः कश्चन स्यूतः तस्य दृष्टिगोचरः अभवत्। यद्यपि धनं प्राप्य केशवशास्त्री सन्तुष्टः, तथापि शिवाजीमहाराजस्य औदार्यं ज्ञात्वा सः नितरां लज्जितः अभवत्।